सरस्वती सधीभिरस्तो शमभिषाचा शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः स्वाहा। ॐ शन्ना सद्यस्य पतयो भवन्तो शन्नो अर्वन्ता शमुसन्तु गावः शन्नर्भः सुकृता स्वस्ताः शन्नो भवन्तु पितरो हवेषु स्वाहा। ॐ शन्नो अजयैकपादेवो अस्तु शन्नो हिर्वुध्यः शं समुद्रः शन्नो अपाकपाद्भिरुरस्तु शन्ना वृष्णिर्भवतु देवगोपा स्वाहा। ॐ इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदेशं चतुष्पदे स्वाहा। ॐ शन्नो माता भवतां शन्नस्तवतु सूर्यः शन्नः करिक्रतद्देवः पर्जन्यो अभिवर्षतु स्वाहा। ॐ महानिशं भवन्तु नः शं रात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवतामहोभिः शन्न इन्द्रावरुणा रातहव्या शमिन्द्रा सोमा सुविताय संयोः शन्न इन्द्रा भूषणा वाजसातो स्वाहा। ॐ शन्नो देवीरभिष्टया वो भवन्तु पीतये संयोरभिस्वस्तिनः स्वाहा। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिराकाशादिलोषधया शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः।